श्रीमन नारायणीयम 59वां दशकम वेणुगान त्वत्वपुन्नवकलाय कोमलम प्रेमदोहनमशेषमोहनम ब्रह्मतत्वपरचिन्मुदात्मकम वीक्षसं मुमुहुरन्वहं स्त्रिय मन्मथोन्मथितमानसाक्रमत्तद्विलोकनरतास्ततस्तत गोपिकास्तवनसेहिरे हरे काननोपगतिमप्यहर्मुखे निर्गते भवति दत्तदृष्टय स्वगतेन मनसा मृगेक्षणा वेणुनाथमुपगम्य दूरदस्त्वद्विलासकथयाभिरेमिरे काननान्दमितवान् भवानपि स्निग्धपादपतले मनोरमे व्यत्यया कलिदपादमास्तिद प्रत्यपूरयद वेणुनालिकाम् मारबाणधुदकेचरीकुलम् निर्विकारपशुपक्षिमण्डलम् द्रावणम् च दृशदामपि प्रभो तावकम् व्यजनि वेणुपूजितम् वेणुरन्ध्रतरलाङ्गुलीदलम् कालसञ्चलितपादपल्लवम् तस्थितम् तव परोक्षमप्यहो संविचिन्त्य मुमुहुर्व्रजाङ्गना निर्विशङ्गभवदङ्गदर्शिनि केचरी खगमृगान् पशूनपि त्वत्पदप्रणयिकाननम् च ता धन्यधन्यमिति नन्वमानयन् आपिबेयमधरामृतम् कदा वेणुभुक्तरसशेषमेकदा दूरतोपतकृतम् दुराशयेत्याकुला मुहुरिमासमामुहन् प्रत्यहम् च पुनरिद्धमङ्गनाच्चित्तयो निजनितादनुग्रहात् बत्तरागविवशास्त्वयि प्रभो नित्यमापुरिह कृत्यमूढताम् रागस्तावज्जायते हि स्वभावान्मोक्षोपायो यत्नदस्यान्नवा स्यात् तासाम् त्वेकम् तद्वयम् लब्धमासीत् भाग्यम् भाग्यम् पाहि माम् मारुतेश ॐ नमो भगवते वासुदेवाय श्रीकृष्णपरमात्मने नमः।